ॐ नमः सच्चिदानन्दरूपाय परमात्मने ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये। प्रकृतिः पञ्चभूतानि ग्रहा लोकास्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः ध्येयो रैवतको विन्ध्यो गिरिश्चारावलिस्तथा गंगा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी कांची अवंतिका वैशाली द्वारिका ध्येया पुरी तक्षशिला गया प्रयागः पाटलीपुत्रं विजयानगरं महत् इन्द्रप्रस्थं सोमनाथस्तथा मृतसरः प्रियम्। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता सद्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थः सताङ्गिरः एष ज्ञाननिधिश्रेष्ठः श्रद्धेयो हृदि सर्वदा। अरुन्धत्यनसूया च सावित्री जानकी सती द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च प्रणम्या मातृदेवताः। श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा शिविश्च रन्तिदेवश्च पुराणोद्गीतकीर्तयः बुद्धा जिनेन्द्रा गोरक्षः पाणिनिश्च पतञ्जलिः शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ झूलेलालोऽथ चैतन्यस्तिरुवल्लुवरस्तथा नायन्मारालवाराश्च कम्बश्च बसवेश्वरः देवलो रविदासश्च।